भवति अनिष्टादपि नाम दुस्सहात् मनस्विनीनां प्रतिपत्तिरीदृशी विचारमार्गप्रहितेन चेतसा न दृश्यते तच्च कृशोदरी। सामान्यार्थः बहु गम्भीरः नास्ति। भवति अनिष्टादपि नाम दुस्सहात्। दुस्सहात् सोढुम् अशक्यात्, दुःखेनापि सोढुम् अशक्यात्। अतीव दुस्सहं यद् दुःखं भवति, सोढुम् अशक्यं यद् दुःखं भवति, तेन दुःखेन अनिष्टात्, अनिष्टं नाम दुःखं, तेनापि कारणेन एतादृशी प्रतिपत्तिः, ईदृशी प्रतिपत्तिः नाम तपादि आचरणम्, अद्यत्वे तु सूयिसैड्, उद्बन्धनम्, एतत् सर्वं भवति। अतिदुस्सह वेदना वर्तते चेत् किं करोति? अन्यः उपायो नास्ति। अद्यत्वे तत् उद्बन्धन मरणं सरलं जातं, परन्तु आत्महत्या तु दोषाय इति तेषु दिवसेषु एतादृश तपादिप्रचरणं, प्रवासः, निरन्तरप्रवासः इत्यादि मार्गाः अन्विष्यन्ते। परन्तु विचारमार्गप्रहितेन चेतसा, चेतः नाम मनः, विचारमार्गे प्रहितः, प्रेषितः। बहु विचारयामि चेदपि, मम मनसा बहु विचारयामि चेदपि तच्च न दृश्यते त्वयि। तव विषये तादृश दुस्सह पीडा अस्ति इत्यपि अहं विभावयितुं न शक्नोमि। तर्हि किमर्थं? तपः किञ्चित् फलं प्राप्तुं सर्वाणि फलानि सिद्धानि, किञ्चित् दुःखपरिहारार्थं भवत्याः दुःखप्रसङ्गः कः इति कथयति। भवति अनिष्टात् अपि नाम दुस्सहात् मनस्विनीनां प्रतिपत्तिः ईदृशी विचारमार्गप्रहितेन चेतसा न दृश्यते तत् च कृशोदरी त्वयि। दुस्सहात्, दुस्सहात् नाम सोढुम् अशक्यं, दुःखेनापि सोढुम् अशक्यं दुस्सहं, दुःखेनापि सोढुम् अशक्यं दुस्सहं। बहु प्रयत्नपूर्वकं कष्टमपि अनुभूयापि सोढुं न शक्यते। दुःखं बहुविधं भवति, किञ्चित् सोढुं सह्यं दुःखमपि भवति, असह्यं दुःखमपि भवति, दुस्सहं दुःखमपि भवति। दुस्सहं सूपर्लेटिव्। अति कष्टेनापि तद् दुःखम् सोढुं न शक्यते, नाम कथमपि तत् सोढुं न शक्यते। तादृश दुःखं यदि भवति तर्हि मनस्विनीनां, ये मनस्विनः, अहम् उक्तवान् खलु मनः अस्य अस्ति इति मनस्विनी। मनः सर्वस्यापि भवति। तर्हि मनस्विनी इति किमर्थम् इत्युक्ते प्रशस्तं मनः। ये खलु सुकुमार मनसः भवन्ति, विवेकवत्यः भवन्ति, ये खलु भावनानां स्वीकरणे, भावनानाम् अङ्गीकरणे समर्था भवन्ति, ते मनस्विनः, ते न सहन्ति। एकः भावना एव अन्तः बुद्धौ वा मनसि वा न प्रविशति, सः सर्वं सहते। अतः फैन् मैण्डेड् पीपल्, मनस्विन्यः, ते सोढुं न शक्नुवन्ति। तादृश मनस्विनीनां ईदृशी प्रतिपत्तिः नाम तप आदि आचरणं, तपसः आचरणं वा, प्रव्रजनं वा, देशाटनं वा, सन्न्यसनं वा, अथवा देहत्यागादिकं वा। सती अपि देहत्यागम् अत एव खलु कृतवती। एकवारं स्वयमेव पार्वती अत एव खलु देहत्यागम् कृतवती दक्षयज्ञे, अवमाननां सोढुम् अशक्ता सती। अतः एतादृशप्रतिपत्तिः भवति। परन्तु विचारमार्गप्रहितेन चेतसा, विचारस्य मार्गः, बहु विचारं करोमि, भवत्याः तादृशं कोऽपि भवितुम् अर्हति वा इति यावद्दूरमपि, यावदधिकमपि अहं विचारं करोमि, मम मनः प्रहिणोमि, प्रेषयामि,
तथापि न दृश्यते तत् त्वयि हे कृशोदरी तादृशं कारणमपि भवत्याः विषये अहं न पश्यामि। दुस्सहात् सोढुमशक्यात् अनिष्टात् व्याख्याता लिखति भर्त्रादिकृतादपि। नाम भर्ता नाम कष्टमेव ददाति इति सिद्धं मलिनाथस्य मतेन। साधु किं कुर्मः? भर्त्रादिकृतात् अनिष्टात् अनिष्टात् लिखति खलु। भर्त्रादिकृत् आदिशब्दो वर्तते, आश्वासनमस्ति। भर्त्रादिकृतात् अपि अनिष्टात् मनस्विनीनां धीरस्त्रीणां ईदृशी तपश्चरणलक्षणा प्रतिपत्तिः प्रवृत्तिः। प्रतिपत्तिस्तु गौरवे प्राप्तौ प्रवृत्तौ प्रागल्भ्ये इति केशवः। भवति नाम, नाम इति संभावनायां, नाम इति मिथ्यार्थे आगतम्। अत्र संभावनायां भवति नाम, नाम प्रायः भवति संभावनायां। नाम इति अव्ययं बहुषु अर्थेषु प्रयुज्यते। भवति नाम, भवतु नाम, भवतु नाम इति कथयामः खलु। भवतु नाम, भवतु नाम इति तु वयं कथयन्त एव स्मः। तत्र संभावनायां, तत्र मिथ्यार्थेन। विचारमार्गे प्रहितेन चेतसा चित्तेन तत् तादृशम् अनिष्टं हे कृशोदरी त्वयि न दृश्यते। विचार्यमाणे अपि तदपि न अस्ति असंभावितत्वात्। भवत्याः विषये तादृशं कष्टम् अस्याम् अवस्थायां भवितुं नार्हति, तस्मात् तदपि नास्ति। एतत् अत्र अधिकं तु अलभ्य शोकाभिभवेयमाकृतिः विमानना शुभ्रुकुतः पितृगृहे पराभिमर्शो न तवास्ति कः करं प्रसारयेत् पन्नगरत्नसूचये। तत्र किं वदति? भर्त्रादि कृतात् सोढुमशक्यात् दुःखादित्युक्तवान् खलु। भर्ता पिता कन्यायाः क्लेशदातारः कदा कदाचित् सर्वे इतरे भवन्त्येव। यद्यपि क्लेशदातार इति वक्तुं न शक्यते, कदाचित् तस्याः क्लेशाय कल्पेत। पिता तु योग्यमेव वदेत्, परन्तु सा न इच्छति चेत् क्लेशो भवति। अतः अत्र पितृगृहे वा नो चेत् कोऽपि अन्यः पुरुषः किमपि अपराधं कृतवान् वा इत्युक्ते तदपि विचारमार्गमेव। अहं यावदधिकं चिन्तयामि कियद् एतस्याः विषये अनेन किमर्थं चिन्तनीयमिति प्रश्नस्य समाधानं नास्ति। सा कुत्रचित् तपः करोति, एष तन्मार्गे आगतः, जलं दत्तवती पीत्वा गन्तव्यं, फलं दत्तवती खादित्वा गन्तव्यं, धन्यवादाः इति वक्तव्यम् अधिकाधिकं। किमर्थम् एष विचारमार्गे प्रवर्तते न जाने, अस्ति लीला वर्तते। अलभ्य शोकाभिभवेयम् आकृतिः। भवत्याः या एषा आकृतिः आकारः, शोके शोकस्य यः अभिभवः, अभिभवो नाम तिरस्कारः, आहतिः, शोकस्य आहतिः तत् भवितुमेव नार्हति, लब्धुमेव नार्हति। इदं यत् भवत्याः स्वरूपं वर्तते तत् शोकस्य आस्पदं कदापि भवितुं नार्हति। तादृश आकारविशेषेणापि नाम सर्वसम्पन्नः यः पुरुषः तस्य शोकप्रसङ्गः कः? अलभ्य शोकाभिभवा इयम् आकृतिः। विमानना शुभ्रुकुतः पितुर्गृहे, पितुः गृहे जनकस्थाने विमानना तु भवत्याः विषये भवती एतादृश वात्सल्यशोभिनी वर्तते। भवत्याः पितरौ भवतीं दृष्ट्वेव कृतार्थौ जातौ। तादृशसन्दर्भे ते किमर्थं भवत्याः विमाननां कुर्वन्ति? विमानना नाम अपमाननं। पितुः गृहे अपमानस्य प्रसङ्गस्तु नास्ति। कुतः? भवत्याः रूपमेव तादृशं वर्तते, कोऽपि अपमाननं कर्तुमेव न शक्नोति। नाम तथा केषाञ्चन शिशूनां दर्शनमात्रेण वात्सल्यभावः भवति खलु केषु जनेषु। अतः पार्वती खलु सा, अतः विमानना पितुर्गृहे न भवति। एकः भवितुमर्हति,
त्वदीयमेतत् अतिलोक त्रिलोक सौंदर्यं विबोधितं वपुः इति वर्तते खलु तादृश सौंदर्यमेतत् राशिभूतं सौंदर्यं दृष्ट्वा कश्चित् कोऽपि परः कोऽपि जनः कमपि किंविधमपि अपराधं कर्तुं शक्नोति पर अभिभवः परेण अभिभवः भवितुमर्हति परन्तु अहं न पश्यामि तदपि पराभिभव पराभिमर्शो न तवास्ति तव पर अभिमर्शोऽपि नास्ति इतरस्य अभिमर्शः स्पर्शनं वा दर्शनं वा नो पॉसिबिलिटी किमर्थं कन्या तु वर्तते कश्चित् अपराधं तु कुर्यादेव इत्युक्ते कः करं प्रसारयेत् पन्नगरत्नसूचये सर्पस्य शिरसि उपरि सर्पस्य शिरसि यद् रत्नं वर्तते तद्रत्नम् आहर्तुं को वा करं प्रसारयिष्यति स तु रत्नं भवितुमर्हति सौन्दर्य राशीभूतं सौन्दर्यं तु भवति भवितुमर्हति परन्तु कोऽपि भवत्याः सकाशे अहं परमेश्वरः एतावत् कालं स्थातुं शक्तः अन्यस्तु स्थातुमपि न शक्नोति अन्यस्तु स्थातुमपि न शक्नोति तेजस्विनीपि वर्तते खलु त्रिलोकसौन्दर्यं विबोधितं वपुः वर्तते परन्तु तेन सह तेजस्विनी अपि सा वर्तते समीपे आगन्तुं न प्रभवति चेत् अभिमर्शम् अवमर्शं वा दर्शनं वा कः कुर्यात् तादृशसाहसं कस्य वर्तते तस्मात् नास्ति एव दुःखस्य प्रसङ्गः इति कथ्यते हे शुभ्रू भ्रू इत्युक्ते शोभना शोभने भ्रुवौ यस्याः सा शुभ्रूः भ्रूः नाम जानन्ति ऐब्रो शुभ्रू इयं त्वदीया आकृतिः मूर्तिः इयं त्वदीया आकृतिः इज इक्वल टू मूर्तिः अलभ्यः इज इक्वल टू लब्धुम् अनर्हः प्राप्तुम् अयोग्यः शोकेन केन प्राप्तुम् अशक्यः शोकेन प्राप्तुम् अशक्यः भर्त्रादि अवमानजेन दुःखेन अभिभवः तिरस्कारः यस्याः सा तथोक्ता दृश्यते इति शेषः भर्ता वा पिता वा पार्श्वजनो वा परजनो वा तादृश इतरजनैः जनितेन यो अभिभवः अभिभवो नाम तिरस्कारः अटैक अभिभवो नाम अटैक अवमानेन पितृजन्य अवमानेन अटैक भर्तृजन्य अवमानेन तिरस्कारः तादृश तिरस्काराणां प्रसंगभूतः मूर्तिः भवदीया नास्ति इत्युक्ते भवदीया मूर्तिः तादृशी वर्तते यत् संसारे कोऽपि तां स्नेहेन स्वीकरोत्येव अभिभवं कर्तुं कस्यापि सामर्थ्यमेव न भवति क्वचित् कानिचन रूपाणि तादृशानि भवन्ति यानि तिरस्कर्तुमपि न शक्यन्ते अभिभवं कर्तुमपि न शक्यन्ते इति अर्थं कालिदासः वर्णयति तादृशी तत्र भवती वर्तते असंभावितस्य अयमर्थः इत्याह कुतः पितुः गृहे विमानना अवमानः कुतः भवत्याः पितृगृहे तु विमानना अवमानना तु भवितुं नार्हत्येव अतीव वत्सला भवती वर्तते पितृगृहे एकैव कन्या किमर्थं ते क्लेशयेयुः अपि च सर्वसम्पत्तिमान् वर्तते न संभाव्यते एव न च अपि अन्यस्मात् भावी इत्याह पराभिमर्शः परधर्षणम् अभिमर्शो नाम धर्षणं धर्षणम् इज इक्वल आल्सो अटैक बलात्कारः धर्षणं धर्षणम् इति बलात्कारस्यैव संस्कृते धर्षणमेव रामायणादिषु रावणादि सीतापहरणादि सन्दर्भेषु धर्षणधातुरेव प्रयुक्तः अतः इदम् अद्यत्वे बहु प्रचारे वर्तते खलु स्त्रीणाम् उपरि अत्याचारः धर्षणं सर्वत्र धर्षणमेव धर्षणशब्दः व्यावहारिकः इदानीम् अपेक्षितः व्यवहारार्थम् अपेक्षितः शब्दः परधर्षणं तु तव नास्ति कुतः इत्युक्ते पन्नगरत्नसूचये फणिशिरोमणिशलाकां
सर्पाणां शिरसि रत्नशलाका भवति इति कवयः वर्णयन्ति। रत्नमिति मोहेनापि सर्पस्य सर्वेषां सर्पाणां शिरसि न भवति रत्नम्। उत्तमोत्तमसर्पाणां शिरस्येव भवति, जाति सर्पाणामेव उपरि शिरसः उपरि भवति। तादृश उत्तमसर्पस्तु तथैव विषवानपि भवति, तथैव मारयत्यपि। एतत् ज्ञात्वा कोऽपि रत्नमस्ति इति कृत्वा तत्र हस्तं निक्षिपति वा? अविवेकी कोऽपि न करोति। तद्वदेव भवत्याः सकाशे दर्शनं तु दूरे, समीपम् आगन्तुमेव न प्रभवन्ति। तस्मात् किमर्थं एषा प्रवृत्तिः इति विचारमार्गप्रहितेन मनसा तस्य मनः ट्रावेल् करोति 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 कुत्रापि गच्छति नाम। शलाका इत्युक्ते शलाकावत् शलाका, रत्नशलाका इति वदति। शलाका इत्युक्ते दीर्घं मेटालिक् बार् सूची। शलाका परीक्षा इति। शलाका परीक्षा पेन् अपि एतदाकारे मेटल् मध्ये यद्यद् वर्तते तत्सर्वं शलाका इत्युच्यते। अञ्जनशलाका इत्यपि उच्यते। स्त्रियः अञ्जनं नेत्रेषु स्थापयितुमपि एकं सूचीसदृशं काष्ठं प्रयुञ्जते। अञ्जनशलाका इति अस्माकं काव्येषु संस्कृतनाटकेषु अपि वर्तते। तदारभ्य वर्तते तत्। सौन्दर्यशास्त्रं तु संस्कृते बहु वर्तते, शास्त्रमेव वर्तते। किमित्यपास्य आभरणानि यौवने, किमिति अपास्य आभरणानि यौवने धृतं त्वया वार्धकशोभिवल्कलं वद प्रदोषे स्फुटचन्द्रतारका विभावरी यद्यरुणाय कल्पते। पुनः प्रश्नमेव पृच्छति, किमिति केन कारणेन, किम् इति अपास्य आभरणानि यौवने धृतं त्वया वार्धकशोभि वल्कलं वद प्रदोषे स्फुटचन्द्रतारका विभावरी यदि अरुणाय कल्पते। किमिति केन कारणेन, किमिति केन हेतुना, केन कारणेन अपास्य आभरणानि, आभरणानि अपास्य, बहुविध आभरणानि दूरीकृत्य असुक्षेपे, असुक्षेपे इति धातोः ल्यप् अपास्य, एवञ्च विविधानि आभरणानि सर्वाण्यपि दूरीकृत्य कदा आभरणानि दूरे स्थापयन्ति वार्धके, परन्तु यौवने अत्यंत सुकुमार यौवने आभरणानि दूरीकृत्य त्वया वार्धकशोभि, वार्धक्ये यत् शोभते, वृद्धावस्थायां यत् शोभते तादृशं वल्कलं, सामान्य वस्त्रं, वल्कलवस्त्रं, वल्कलं नाम वृक्षत्वचः निर्मितं वस्त्रं वल्कलमिति कथयन्ति। वृक्षस्य त्वचः अपि वस्त्राणि निर्मीयमाणानि आसन्निति प्रायः मुन्याश्रमेषु तपस्विनां तत् रामायणे वल्कलधारी भगवान् रामचन्द्रः इत्यादि वर्णयन्ति। तादृश दुकूलं नाम अपोजिट्, वल्कलस्य अपोजिट् दुकूलं नाम अत्यन्तमहार्घं वस्त्रम्, अत्यन्तशोभनम्, अत्यन्त ओजस्वी तेजस्वी वस्त्रं, तत् दुकूलं भवति। महाराजानाम् इतरेषाञ्च धनिनां धर्तुं योग्यं। वल्कलं सामान्यजनानां, सन्यासिनां, तपस्विनां। यौवने किमिति केन हेतुना यौवने त्वया आभरणानि अपास्य विहाय वृद्धस्य भावो वार्धकं, वृद्धस्य भावः वार्धकं, वार्धक्यम् इति न भवति, वार्धकमित्येव भवति। मनोद्यत्वात् वुञ् प्रत्ययः, वार्धकं वृद्धसङ्घाते वृद्धत्वे वृद्धकर्मणि इति विश्वः। वार्धकम् इति शब्दः वृद्धानां सङ्घातः, तत्रापि वार्धकम् इत्युच्यते। यत्र सर्वे वृद्धाः भवन्ति, वृद्धाश्रमेषु वृद्धानां समूहो भवति खलु, तत्रापि वार्धकम् इत्युच्यते। वार्धकं नाम वृद्धानां समूहः, ग्रूप् इत्यर्थेपि वर्तते। वृद्धत्वे
वृद्धत्व अवस्थायामपि वर्तते वृद्धकर्मणि वृद्धोचितानि यानि कर्माणि तेषु कर्मसु अपि वार्धकमित्युच्यते इति विश्वः तत्र शोभते इति वार्धकशोभि नाम वार्धक्यावस्थायां यत् शोभते तादृशं वल्कलं किमर्थं धृतं प्रदोषे वद प्रदोषे स्फुटचन्द्रतारका अत्र प्रदोषः पौर्णमासी प्रदोषः पौर्णमास्याः दिने इति संभावनीयं तस्मिन् प्रदोषे यस्मिन् प्रदोषे प्रदोषो नाम रात्रिमुखं रात्र्यारम्भः प्रदोषशब्देन उच्यते तत्र यत्र स्फुटः वर्तते चन्द्रश्च तारकाश्च तादृशी विभावरी शोभना रात्रि विभावरी नाम रात्रि अरुणाय कल्पते झटिति अरुणोदयं सहते वा यत्र रात्रिमुखे पौर्णमास्यां दिने आकाशे प्रकृष्टप्रकाशश्चन्द्रः बहुविधचित्रविचित्राः नक्षत्राणि च शोभायमानानि सन्ति तस्याम् अवस्थायां कोऽपि अरुणोदयं कामयते अथवा इच्छति अथवा योग्यं भवति अरुणोदये जाते चन्द्रस्यापि प्रकाशः निर्गतो भवति नक्षत्राणामपि प्रकाशः कुण्ठितो भवति तादृश अरुणोदयं तत्र मैचिंग भवति वा मैचिंग सेंटर्स इति वर्तन्ते खलु तत्र कल्पते इति शब्दः कल्पते नाम एतादृशी प्रदोषरात्रिः रात्रिमुखं पौर्णमास्यां दिने शोभायमानं रात्रिमुखम् अरुणोदयस्य मैचिंग न भवति परन्तु भवती तदेव करोति इदं रूपं किम् इदं यौवनं किम् एषा अवस्था का इदं वल्कलं किमर्थम् अतः पृच्छामि इति वदति योग्यं वर्तते वदप्रदोषे स्फुटचन्द्रतारका विभावरी यदि अरुणाय कल्पते भवती एव वद अहं न वदामि इदं भवती एव समाधानं वदतु तत्र अरुणोदयं सहते वा न सहते खलु तर्हि किमर्थं धृतवती वद ब्रूहि प्रदोषे रजनीमुखे स्फुटाः प्रकटाः स्फुटाः इज इक्वल टू प्रकटाः के प्रकटाः चन्द्रतारकाः च यस्याः बहुव्रीहि समासः सा स्फुटचन्द्रतारका विभावरी रात्रिः विभावरी इज इक्वल टू रात्रिः अरुणाय सूर्याय कल्पते तत्र झटिति सूर्योदयो भवति चेत् सर्वा शोभा नष्टा मैचिंग न भवति यदि अरुणं गन्तुं कल्पते किं वद ब्रूहि किञ्चित् अब्स्ट्राक्ट ऐडिया अस्ति अनन्तरम् उत्तमं पृच्छति दिवं यदि प्रार्थयसे वृथा श्रमः दिवं यदि प्रार्थयसे तपसः माध्यमेन किं कामयन्ते स्वर्गं प्राप्तुम् इच्छन्ति स्वर्गस्य कृते खलु तपः कुर्वन्ति तर्हि द्यौः नाम स्वर्गलोकः दिवं नाम द्वितीया एकवचनं दिवं यदि प्रार्थयसे स्वर्गलोकं यदि प्राप्तुमिच्छति भवति वृथा श्रमः तपसः श्रमः नावश्यकः किमर्थं पितुः प्रदेशास्तव देवभूमयः अरे स्वर्गः कुत्र वर्तते भवत्याः मायिका मध्ये वर्तते भवत्याः मायिका एव स्वर्गः भवत्याः जननीगृहमेव जनकगृहमेव वर्तते देवभूमिः पितुः प्रदेशाः तव देवभूमयः उत्तराखण्डस्य देवभूमिः इति वर्तते खलु सैन् बोर्ड् तद्वत् देवभूमयः सर्वे अपि भवतः पितुः गृहे कुबेरस्तत्र वर्तते साक्षात् परमेश्वरस्तत्र वसति कैलासशिखरं तत्र वर्तते अप्सरसः गन्धर्वाः किन्नराः किंपुरुषाः सर्वे तत्र विहरन्ति सुमेरु शृङ्गः तत्र वर्तते यस्योपरि इन्द्रादि देवताः वर्तन्ते अतः स्वर्गप्राप्त्यर्थं तु भवत्या तपः न करणीयम् अथोपयन्तारम् इदानीं मार्गे आयाति इदानीम् एकम् अवशिष्टं योग्यं भर्तारं कामयित्वा अपि तपः करोति इव भासते अथ उपयन्तारं कथ उपयन्ता नाम पाणिग्रहणस्य कर्ता
नाम उपयन्ता नाम उपयन्ता उपयमः नाम विवाहः उपयमो नाम विवाहः तस्य कर्ता उपयन्ता नाम विवाहकर्ता विवाहकर्तारम् अन्विष्य यदि तपः करोति तथापि अलं समाधिना तथापि तपः अलं मास्तु अलम् इति निषेधे समाधिना अलम् अलं शब्दे योगे तृतीया भवति अतः समाधिना तपसा अलं मास्तु तपः मास्तु कुतः न रत्नम् अन्विष्यति मृग्यते हि तत् रत्नं कदापि स्वयं न अन्विष्यति रत्नस्य मृग्यते मृग्यते नाम अन्विष्यते रत्नं न तु अन्विषति रत्नं न अन्विष्यति परन्तु अन्विष्यते अन्विष्यति इत्युक्ते कर्तरि अन्विष्यते इत्युक्ते कर्मणि अतः रत्नं यदस्ति तत् अन्वेषणस्य मृग्यं भवति योग्यं भवति स्वयं रत्नम् अन्यपदार्थम् अन्विष्य अन्विष्य न गच्छति लोके अतः परित्यजतु समाधि स एव आगच्छति अन्विष्य भवत्या किमर्थं तपः करणीयम् यः पाणिग्रहणं कर्तुं भवतीं कर्तुम् अर्हः वर्तते शक्तो वर्तते समर्थो वर्तते अन्विष्य आगच्छति स्टाप् करोतु अद्यैव स्टाप् अतः येन केनापि प्रकारेण तपसः करणं योग्यम् अहं न मन्ये इति वदति दिवं स्वर्गं प्रार्थयसे कामयसे यदि तर्हि श्रमः तपश्चरणप्रयासः श्रमो नाम तपःकरणजनितः आयासः वृथा निष्फलः यदि स्वर्गार्थं तप्यसे ततः श्रमं मा कार्षि स्वर्गार्थमेव तपः करोति तर्हि अद्यैव तपः स्थगयतु अपेक्षैव नास्ति कुतः तव पितुः हिमवतः प्रदेशाः एव देवभूमयः स्वर्गपदार्थः स्वर्गो नाम कः हिमवत्पर्वतशिखराण्येव स्वर्गः सर्वाः देवताः तत्रैव वसन्ति तस्मात् श्रमं तत्रत्याः इत्यर्थः अत उपयन्तारं वरं प्रार्थयसे उपयन्ता नाम वरः अथ उपयन्तारं वरं प्रार्थयसे तर्हि समाधिना तपसा अलम् कुतः न कर्तव्यम् इत्यर्थः अलम् शब्दस्य निषेधः निषेध्यस्य निषेधं प्रति कारणत्वात् तृतीया अलम् शब्दयोगे तृतीया भवति तथा हि रत्नं कर्तृ न अन्विष्यति न मृगयते ग्रहीतारम् इति शेषः रत्नं मम मां कोहिनूर् मां कः स्वीकरोति मां कः स्वीकरोति मां कः स्वीकरोति सर्वत्र अन्विष्य अन्विष्य गच्छति वा प्रार्थयित्वा प्रार्थयित्वा गच्छति वा कोहिनूर् कुत्र अस्ति इति ज्ञात्वा सर्वे तत्र धावित्वा तत् अपहर्तुं सर्वे प्रयत्नशीलाः भवन्ति अतः रत्नस्य स्वभावः न रत्नम् अन्विष्यति मृग्यते हि तत् भवति अपि तादृशी इत्यर्थः किन्तु तद्रत्नं मृग्यते ग्रहीतृभिः इति शेषः न हि वरार्थं त्वया तपसि वर्तितव्यं वरस्य कृते भवत्या तपसि न प्रवर्तितव्यं किन्तु तेनैव त्वदर्थम् इत्यर्थः यो यः कश्चित् भवतः भवत्याः सम्भावितवरः सः भवतीं प्राप्तुं तपः कुर्यात् तस्य टर्न् वर्तते नंबर तस्य वर्तते भवत्याः नास्ति अतः परित्यज इति आत्मानमेव कथयति नाम कियत् परितोषः एतादृश कथनानन्तरं तम् आगतं पुरुषं परमेश्वरं यदा सा जानाति तर्हि तस्य मानसिकस्थितिः कियत् सन्तुष्टा भवितुमर्हति इति विचारयन्तु नाम अन्विष्यैव खलु आगतः न भवती अन्वेषणं बहु सुन्दरं वर्तते वक्ता तु साक्षात् परमेश्वर एव खलु आगतस्तु ब्रह्मचारिवेषेण इदानीं सा निश्वासं कृतवती वा न जानीमहे एष दृष्टवान् तस्याः निश्वासं
నివేదితం నిశ్వసితేన సూక్ష్మణ మనస్తు మే సంశయమేవ గాహతే నదృశ్యతే ప్రార్థయితవ్యయేవ తే భవిష్యతి ప్రార్థిత దుర్లభ కథం. యదైవ పరమేశ్వర ముఖాత్ ఉపయంతృ శబ్ద శ్రవణమభవత్ అథోపయంతారం ఇది ఉక్తవాన్ తదా సా బహు దీర్ఘం ఏకం నిశ్వాసం కృతవతీవ ఏష అనుభూతవాన్. కదాచిత్ ఆరోప్యాపి కథయామః ఖలు. అతః నివేదితం నిశ్వసితేన సూక్ష్మణ ఊష్మణా సహితేన ఊష్మ నామ ఘర్మవాయు ఊష్మణా సహితేన దీర్ఘ నిశ్వాసేన నివేదితం ప్రకటితం నామ తస్మిన్నేవ క్షణే యస్మాత్ స మమ అపి తాదృశ భాగ్యం వా ఇది కిమపి హావభావం వ్యక్తీకృతవతి తేన మయా అవగతం ఇది స్వయం కథయతి. నివేదితం నామ ప్రకటితం. ఓ భవతి వరార్థమేవ తపః కరోతి ఇది మయా ఇదానీం అవగతం. నివేదితం నిశ్వసితేన సూక్ష్మణ పరంతు మనస్తు మే సంశయమేవ గాహతే. తథాపి మమ మనసి సంశయేవ వర్తతే. గాహతే నిమజ్జతి. మమ మనః సంశయేవ పతతి. నామ నిశ్చేతుం న శక్నోమి. కిమర్థం ఇత్యుక్తే న దృశ్యతే ప్రార్థయితవ్య తే. త్రిభువనే అత్ర భవత్యా ప్రార్థయితుం యోగ్యః పురుష ఏవ నాస్తి యదా భవత్యాః రూప సౌందర్య వంశ కుల యౌవన రూప సంపత్త్యా యా సంపత్తిః కుల ఐశ్వర్య యౌవన సౌందర్య సంపత్తిః భవత్యాః సకాశే యా వర్తతే తాదృశ్యాః భవత్యాః ప్రార్థయితవ్యః పురుషः ఏవ లోకే నాస్తి. न दृश्यते प्रार्थयितव्य एव ते. व्हाट ए कॉम्प्लिमेंट. न दृश्यते प्रार्थयितव्य एव ते. भवत्या प्रार्थयितुं योग्यः पुरुष एव नास्ति. यदा प्रार्थित दुर्लभ कथं कः सः वराकः. प्रार्थितः सन्नपि दुर्लभो भवति. कः सः वराकः. प्रार्थितः सन् दुर्लभ लब्धुम अयोग्योपि वर्तते लोके. मम मनसि संशयो नाट ए पॉसिबिलिटी. यदा भवत्याः प्रार्थयितुं योग्य एव पुरुषः दुर्लभः स्यात् तर्हि भवत्या प्रार्थितः सन्नपि दुर्लभो वर्तते सः. हाउ इज इट. नाट ए पॉसिबिलिटी. अतः संशयो. तत्र प्रार्थना शब्दस्योपरि ट्विस्टिंग कृत्वा ब्यूटिफुल. न दृश्यते प्रार्थयितव्य एव ते भविष्यति प्रार्थित दुर्लभ कथम. सः कथं प्रार्थित दुर्लभः भविष्यति. सुलभस्तु जातः खलु. आगते एव खलु. अतः एव वदति. तस्य तादृशं धैर्यं वा भवत्या प्रार्थितः सन् नाङ्गीकरोति. नाट ए पासिबिलिटी. किं साहसमिदं. किं तत् साहसम्. अथवा कोसौ वदतु. अहं तं प्रतिबोधयामि अथवा यत् करणीयं तत् करोमि. संवादः मैत्री तु जाता. अतः सख्याः कृते किमपि करणीयम्. अतः पृच्छति. सोष्मणा निश्वसितेन सोष्मणा निश्वासवायुना निवेदितं प्रकटितं. किं प्रकटितं. सूचितं. किं सूचितं. चिंतानुभवेन उष्णोच्छ्वासेन ते वरार्थित्वं सूचितं. भवती वरं प्रार्थयित्वा एव तपसि प्रवृत्ता इति काचित् सूचना मया लब्धा. किमुच्यते सूचना कुलु मया लब्धा. तर्हि किं प्रश्नव्यसनेन. तर्हि तूष्णीं भव. किमर्थं प्रश्नं करोति. प्रश्नव्यसनम्. तर्हि किं प्रश्नव्यसनेन इति शङ्कायां स वदति मनस्तु तथापि मे मनः संशयमेव गाहते प्राप्नोति. कुतः संशयः इत्युक्ते कुतः ते तव कृत्यानां कर्तरि वा इति षष्ठी. प्रार्थयितव्यः
ప్రార్థయితుం అర్హః ప్రార్థయితుం యోగ్యः భవాదృశ్యా మహిళయా ప్రార్థయితుం యోగ్యः పురుష ఏవ భవితుం నార్హతి యదా న దృశ్యతే ప్రార్థిత దుర్లభः ప్రార్థితో యో దుర్లభः భవత్యా ప్రార్థితः సన్ భవతీం యః నాంగీకరోతి న పరిణయతే ఏతత్ కథం ప్రార్థిత దుర్లభः కథం కథమితి ప్రశ్న ఏవ మమ సంశయः కథం భవిష్యతి నాస్త్యేవ ఇత్యర్థः లోకే భవితుమేవ నార్హతి నాట్ ఏ పాసిబిలిటీ వదతు అహోస్థిరః కోపి తవేప్సితో యువా చిరాయ కర్ణోత్పల శూన్యతాంగతే ఉపేక్షతే యశ్లథ లంబినీర్జటా కపోల దేశే కలమగ్ర పింగళ. Now he has gone to the higher level. Who is that guy? తం అధిక్షిపతి తం వరం సంభావితం వరం అధిक्षिपति. अहो स्थिरः इतना स्ट्रांग भी एक आदमी होता है, इतना भी स्ट्रांग एक आदमी हो सकता है. अहो स्थिरः कोपि तव ईप्सितो युवा तव भवत्याः ईप्सितः आप्तुम् इष्टः ईप्सितः आप्तुम् इष्टः प्राप्तुम् इष्टः त्वया प्राप्तुम् इष्टः कोपि युवा युवकः अहो स्थिरः. अरे आश्चर्यम् एतावत् स्थैर्यवान् वर्तते यः चिराय कर्णोत्पल शून्यतां गते यः युवा यः इति उत्तरार्धे वर्तते तं पूर्वमानयन्तु. यः युवा चिराय बहुकाल पर्यन्तं कर्णोत्पल शून्यतां गते कपोले. कर्णोत्पलं नाम कर्णे उत्पलादि पुष्पाणि स्थापयन्ति इति प्राचीनकालेषु अलङ्करण पद्धतिः. विशिष्य महिलाः अत्यन्त शोभनानि पुष्पाणि कर्णेषु स्थापयन्ति. उत्पलमिति पुष्पविशेषः. तत् बहुकालतः एषा परित्यक्तवती. आभरणानि सर्वाणि परित्यक्तवती. अलङ्करणं सर्वं परित्यक्तवती. तपः तु करोति, व्रते वर्तते. अतः यदा कर्णोत्पल शून्यतां गते गण्डस्थले कपोलदेशे, कपोलदेशः नाम असौ प्रदेशः, असौ प्रदेशः स्वभावतः विविधैः रङ्गवर्णैः अनन्तरं लेपनैः कर्णोत्पलादिभिः आभूष्यते स्म. तादृशगण्डस्थलं बहुकालतः तादृशसंस्कारहीनं वर्तते. तादृशे गण्डस्थले श्लथलम्बिनीः जटाः, श्लथाः नाम विक्षिप्ताः, न तु सम्यक् संस्कृताः, इतस्ततः क्षिप्ताः. श्लथाः लम्बिनीः लम्बायमानाः, न तु सम्यक् सम्बद्धाः, सम्यक् पिनद्धाः. तादृशाः कलमाग्रपिङ्गळाः. कलमः नाम सस्यम्. अस्माकं चावल् अस्ति खलु, धान्यं, तस्य कलमः इति नाम. ఈ కలమः यदा फलति तदानीं तस्य वर्णः पिङ्गळवर्णो भवति. रैस् यदा फलति लम्बते खलु, अपि च तस्य वर्णः पिङ्गळवर्णो भवति. अशोभनः कश्चन वर्णो भवति, न तु अत्यन्त सुचारुवर्णः न भवति. जटानामपि स एव वर्णः खलु भवति. सन्यासिनां जटानामपि कलमस्य सस्यधान्यस्य ये सस्यवृक्षस्य, वृक्षः नाम सस्यौषधेः, वृक्ष इति भिन्नः, ओषधिः खलु, सस्यं तु ओषधिः. अतः सस्यौषधेः यः अग्रभागः, एण्ड् पोर्षन्, यत्र धान्यं फलति स पिङ्गळवर्णसहितं धूम्रवर्णं भवति, किञ्चिदिव कषायवर्णमेव भवति, अरुचिरवर्णयुक्तं भवति. तादृशवर्णेन परिणताः केशाः, जटारूपेण केशाः यत्र
उत्पलादि पुष्पैः कस्तूर्यादिभिः सुगन्धि विशेषैः अलङ्करणार्थं योग्यः भवत्याः कपोलः कपोलदेशः गण्डदेशः तस्मिन् गण्डदेशे यदा तद्विपरीततया कलमाग्रपिङ्गळाः जटाः यथेच्छं संस्कारहीनाः लम्बमाना भवन्ति तत् परिष्कर्तुमपि यः न प्रवर्तते अपि च उपेक्षते सः कः युवा अहो स्थिरः एतादृश विक्षिप्त केशपाशवतीं सः अपि तत्र भवतीम् इदानीमपि उपेक्षते सः न परिणयते कः सः अहो स्थिरः एतावानपि स्थिरः कश्चित् किं भवितुमर्हति तादृश अवस्थायां कन्या वर्तते चेत् झटिति आगत्य किञ्चित् तस्याः आश्वासनं करणीयं खलु इति तात्पर्यार्थः अहो चित्रं तव ईप्सितः आप्तुमिष्टः युवा कोऽपि स्थिरः कठिनः वर्तते इति शेषः कुतः यो युवा चिराया चिरात् प्रभृति कर्णोत्पलशून्यतां गते प्राप्ते कपोलदेशे गण्डस्थले श्लथाः इज इक्वल टू शिथिल बन्धनादि संस्कारहीनाः अतएव श्लथकारणेनैव लम्बिन्यः यथेच्छं लम्बमानाः परापतन्त्यः अभिहितो लम्बिन्यः ताः श्लथलम्बिनीः कलमाः नाम शालिविशेषाः शालिधान्यं नाम अस्माकं चावल धान्यं शालिः कलमः व्रीहिः सर्वं समानार्थकं रैस् कलमाः शालिविशेषाः तेषाम् अग्राणि तद्वत् पिङ्गळाः जटाः उपेक्षते यः त्वाम् ईदृशीं दृष्ट्वा न व्यथते यः त्वाम् ईदृश अवस्थां दुरवस्थां प्राप्तां दृष्ट्वापि न व्यथते मनसि व्यथां न प्राप्नोति सः नूनं वज्रहृदयः इत्यर्थः आत्मानमेव निन्दति